स्वस्त्यस्तु नो सौर्षभादिनाथः स्वस्त्यस्तु मोहाद्यजितो जितार्हन् स्वस्त्यस्तु नः शम्भव शम्भवेशः स्वस्त्यस्तु चानन्द्यभिनन्दनोऽर्हन् स्वस्त्यस्तु नः श्रीसुमतिर्मतर्धिः स्वस्त्यस्तु पद्माभजिनः सपद्मः स्वस्त्यस्तु सत्पार्श्व सुपार्श्वदेवः स्वस्त्यस्तु चन्द्राभजिनेन्द्रचन्द्रः स्वस्त्यस्तु पुष्पायुधपुष्पदन्तः स्वस्त्यस्तु नः शीतलार्हन् श्रेयाञ्जिनः स्वस्ति जनाय भूयात् स्वस्तीन्द्रपूज्य क्रमवासु पूज्यः स्वस्त्यस्तु नः श्रीविमलोमलात्मा स्वस्त्यस्तु वै नित्यमनन्तनाथः स्वस्त्यस्तु शर्मावह धर्मनाथः स्वस्त्यस्तु शान्तिर्भवदुःखशान्तिः स्वस्त्यस्तु सानन्दतु कुन्थुनाथः स्वस्त्यस्तु नः शश्वदरोमरार्च्यः स्वस्त्यस्तु नः सल्लय मल्लिनाथः स्वस्त्यस्तु नः श्रीमुनिसुव्रतेशः स्वस्त्यस्तु नः श्रीनमिनाथदेवः स्वस्त्यस्तु नः स्पष्टमरिष्टनेमिः स्वस्त्यस्तु नः पार्श्वगतेन्द्रपार्श्वः स्वस्त्यस्तु धीवर्धनवर्धमानः धीदृग्वीर्यसुखाद्यनन्तसुगुणैर्ये क्षायिकैरञ्चिताः सर्वे श्रीजिनपुङ्गवा भगवतां तेषां गुणस्तोत्रतः ये तत्स्वस्त्ययनादपैति सकलः संक्लेशभावः शुभो भावः स्यात् सुकृतं च तच्छुभविधेरादाविदं श्रेयसे श्रीपञ्चकल्याणमहार्हणार्थं द्रगात्तभाग्यातिशयैरुपेताः तीर्थङ्कराः केवलिनश्च शेषाः स्वस्ति क्रियां नो भृशमावहन्तु स्वस्ति क्रियां नो भृशमावहन्तु ये शुद्धमूलोत्तरसद्गुणानाम् आधारभावादनगारसंज्ञाः निर्ग्रन्थवर्या निरवद्यचर्याः स्वस्ति क्रियासुर्जगते हितानः स्वस्ति क्रियासुर्जगते हितानः ये चाणिमाद्यष्टसविक्रियाढ्याः तथा क्षयावास महानसाश्च राजर्षयस्ते सुरराजपूज्याः स्वस्ति क्रियासुर्जगते हितानः स्वस्ति क्रियासुर्जगते हितानः ये कोष्ठबुद्ध्यादिचतुर्विधर्दी रवापुरामर्श महौषधर्दी ब्रह्मर्षयो ब्रह्मणि तत्परास्ते
स्वस्ति क्रियासुर्जगते हितानः स्वस्ति क्रियासुर्जगते हितानः जलादिनानाविधचारणाये ये चारणाग्र्याम्बरचारणाश्च देवर्षयस्ते नतदेववृन्दाः स्वस्ति क्रियासुर्जगते हितानः स्वस्ति क्रियासुर्जगते हितानः सालोकलोकोज्ज्वलनैकतानं प्राप्तापरञ्ज्योतिरनन्तबोधं सर्वर्षिवृन्दाः परमर्षयस्ते स्वस्ति क्रियासुर्जगते हितानः स्वस्ति क्रियासुर्जगते हितानः श्रेणिद्वयारोहणसावधानाः कर्मोपशान्ति क्षपणप्रवीणाः एते समस्ता मुनयो महान्तः स्वस्ति क्रियासुर्जगते हितानः स्वस्ति क्रियासुर्जगते हितानः समग्रमध्यक्षमिताश्च